देवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिर्बुद्धिः सहिताय श्रीमन्महागणाधिपतये नमः। एतत् प्रधानदेवता श्री महाकाली महालक्ष्मी महासरस्वती ब्रह्मात्मिकायै विनायकं गुरुर्ब्रह्म ब्रह्म विष्णु महेश्वरा सरस्वती प्रणमन्यादो सर्वकार्यार्थसिद्धये मङ्गलमूर्तये नमः। शुभाय भविष्यमारम्भः शुभाय भविष्यमारम्भः। शुभमुहूर्तमस्तु, शुभमुहूर्तमस्तु, शुभमुहूर्तमस्तु। हस्ते जलमादाय सङ्कल्पः पुरिगा। ॐ विष्णु विष्णु विष्णुः। श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्रीब्रह्मणोऽन्यः द्वितीयापरार्धे श्री श्री वराहकल्पे जैवस्वतन्त्रे अष्टाविंशतितमे कलियुगे कलिप्रसञ्चरणे भूलोके जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते एकदेशान्तर्गते पुण्याक्षेत्रे हिमाचलराज्यान्तर्गतो जनपदे ऊना इति नामाख्ये सुपुण्याक्षेत्रे शतद्रोपिपाशा सोमभद्रा नदी नामन्तराले ज्वालामुखी वीणादेवी चिन्तपूर्णे बाबा बालकनाथ सिद्धपीठानां मध्ये रुद्रानन्द धर्मस्थाने कोतला कला नामिने ग्रामे महादेव मन्दिरे शिवालये भगवती जगदम्बा परम्बा दुर्गादिभ्यः सन्निधौ भगवान् महादेवस्य सन्निधौ यः स्थाने विक्रमाशके बौद्धावतारे षष्ठी संवत्सराणां मध्ये रौद्रनाम्नि संवत्सरे नवो उत्तरायणे वसन्त ऋतौ मासानां मासोत्तमे महामाङ्गल्या प्रथमासोत्तमे चैत्रमासे शुभे शुक्ले पक्षे अद्य अष्टम्यां ततः परः नवम्यां सुपर्वणि पुण्यातिथौ अद्य वा सर्वासरस्तु गुरुवासरान्वितायां मीनराशिगते भास्करे शेषेषु ग्रहेषु यथा यथा राशिस्थानस्थितेषु सत्सु एवं ग्रहगुणगणविशेषणा विशिष्टायां गोत्रः नाम मम श्रुति स्मृति पुराणोक्त पुण्याफलप्राप्त्यर्थं मा प्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याः चिरकालपर्यन्त सकलमनप्सितकामना सिद्ध्यर्थं लोके वा रासभायन्तद्वारे वा सर्वत्रेषु विद्यालाभादि प्राप्त्यर्थं मम गुरुरि जन्मकुण्डल्यां वर्षकुण्डल्यां मासकुण्डल्यां गोचरे वा केचित् विरुद्धः चतुर्थाष्टमा द्वादशस्थानस्थितक्रूरग्रहास्तैः संसूचितं संसूचिष्यमाणं यच्च सर्वारिष्ट तद्विनाशद्वारा एकादशस्थानस्थित सुफलप्राप्त्यर्थम् आदित्यादि नवग्रह अनुकूलता सिद्ध्यर्थम इंद्रादि दिक्पाल प्रसन्नता सिद्ध्यर्थम बम बोलो जी आदि दैविकादि भौतिक आध्यात्मिक त्रिविध ताप शांत्यर्थम कायिक वाचिक मानसिक सांसारिक ताप शांत्यर्थम सर्वे उपद्रवाः शमनार्थम अतिवृष्टि अनावृष्टि दुर्भिक्ष भूकंप भूचालादि प्राकृतिक षड्दोष निवारणार्थम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। काले वर्षतु पर्जन्यः, पृथिवीं शस्यशालिनी, लोकोऽयं क्षोभरहिताः, विप्राः सन्तु निर्भया। स्वस्ति प्रजाभ्यो परिपालयन्ता न्यायेन मार्गेण मही महिषा। गोब्राह्मणेभ्यो शुभमस्तु नित्यं। लोकाः समस्ता सुखिनः भवन्तु। शूलेन पाहि नो देवी पाहि खड् ब्रुवन्तु सर्वे। शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टा स्वनेन पाहि चापयामि स्वनेन च प्राच्यां रक्ष प्रतिचां च चण्डिके रक्ष दक्षिणे ब्राह्मणे नाग्निशूलस्य उत्तरस्यां तदेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मास्तदाहुः। खड्गशूलगदादीनि यानि शास्त्राणि चण्डिके करपल्लवसङ्गीनि तैरस्मान् रक्षा सर्वतः। सोम सर्वाबाधा विनिर्मुक्तो धनधान्या सुखान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशया। सर्वाबाधा प्रश्ननं त्रैलोक्यस्याग्रे एवमेव दया कार्यमस्मद्वैरिविनाशनं। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीय इति सनुदेश्य सिद्धिद्वारा क्रियमाणस्य अस्मिन् शतचण्डी महायागकर्मणि अद्य प्रथमदीनादारभ्य अद्य। अष्टमदिपर्यन्तं गणपत्यादीनां सर्वेषाम् आवाहितानां स्थापितानां पूजितानां प्रतिष्ठितानां देवानां यथालब्धोपचारेण पञ्चोपचारेण षोडशोपचारेण वा पूजनं च अहं करिष्ये। तथा च नानागोत्रोत्पन्नानां ब्राह्मणानां द्वारा दुर्गा सप्तशती पाठ श्री मद्देवी भागवत मूल परायण पाठम् अहं करिष्ये। बोलो जी। तथा च जन्म मरण भवरोगादि निवृत्त्यर्थं प्रेमलक्षणारस्वरूपा भक्ति प्राप्त्यर्थं च गोविप्रसाधु कैङ्कर्य सिद्ध्यर्थम् अस्मिन्नेव जन्मनि भगवत्याः साक्षात्कारपूर्वकम् एतत् शतचण्डी महायाग श्रीमद्देवी भागवत मूल परायण पाठं ब्राह्मण द्वारा अहं करिष्ये। तत्रादौ निर्विघ्नता सिद्ध्यर्थं गणेशम्बिकयोः पूजनं च अहं करिष्ये। कुरुष्वः। पुष्पाणि हस्ते गृहीत्वा गणपतिं ध्यायेत्। हरिः ॐ। मा गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमात्वमजासि गर्भधम् अम्बे अम्बिके मालिके नमानयति कश्चना ससस्वतः सुभद्रिका तां पीलवासिनीं मामणिशाम्बिकाभ्यां नमः। ध्यानार्थे आसनार्थे पुष्पाणि समर्पयामि। ॐ सुजातो ज्योत्पादयोपाद्यं हस्तोरर्घ्यमुखे आत्मनि अञ्जलं समर्पयामि। सर्वाङ्गे सुसनानि अञ्जलं। सुजातो ज्योतिका सह शर्म वरोथवासर स्वाहा। वासो अग्रे विश्वरूपागुं सन्दय स्वाहा। वसो वस्त्रं समर्पयामि। वस्त्रान्ते आत्मनीयं जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतेय सहजं पुरस्तादायुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं यज्ञोपवीतमोपन्यामि। यज्ञोपवीतान्ते आत्मनीयं जलं समर्पयामि। युवास्तुवासाः परिवीतागाता सौषयानुभवजायम् तन्धीरासा कवयामयन्ति साध्यो मनसा देवयन्तः। उपवस्त्रं समर्पयामि। वस्त्रान्ते आत्मनीयं जलं। ॐ त्वं गन्धर्वाखनः स्वामिन्द्र स्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान् यक्षमादनुच्यतच्छन्नामि मदन्ता हि जलप्रिया धूकता स्तोकता स्वाभानवो मित्राणि औषधीः प्रतिमोदध्वं कुर्वतीः प्रसुवरीः यस्यायुवासविद्वरी विरुद्धापारुष्णवां माल्यादीनि सुगन्धीनि मालत्यादीनि मया धृतानि पुष्पाणि पूजार्थं प्रतिगृह्यातां। काण्डात् काण्डात् परोहन्ते परोहा परभत्परीमानो दुर्वे बलनो सहस्रे। नमः किल्बिनीं च कवचिनीं च नमो पर्मिणीं च वरूथिनीं च नमः शिवाय च शमसेनाय च नमो दुर्दुर्याय च हरिर्वभोगैः परदेति बाहुल्याय परिमाधमानस्तो नो विश्वावीनामि विद्वान् पुमान् पुमागुं सम्परिपातु। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् आरुवारुकमिव बन्धनामृक्षीयमामृताधूरसि धुर्वधुर्वन्तं धुर्वतां देवानामशिलभितमागुं प्रक्षालनं पूर्वकं आसीदन्तरिक्षगुं शेषायोः स्वाहा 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 देवानि जलं समर्पयामि। उवाचाचकुम्भिणिः बृहस्पति प्रसोदासानो मुञ्चन्त्वगुंहसः देवाज्ञमतन्वता वसन्तो शासीराजन् श्रीमन्महाशरद्भिः समवर्तदाग्रे भूतजातः पतिरेकः आसीत् सदा पूजाया समर्पयामि। गजाननं भूतगणादिसेवितं वैखदोपचारुभक्तममासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। नमो दिव्यै महादिव्यै शिवायै सन्तं नमः। नमः प्रत्यङ्गराय नियतः प्रकाशतां रुद्राय नमो नित्याय गौरी धात्रे नमो नवाजोत्सनाय चन्द्ररूपण्ये सुखाय सतं कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः। नृत्ये भूरितां लक्ष्मीं सर्वाण्ये ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारण्ये ख्यातगृहे कृष्णायै धूम्रायै अतिसौम्याति रुद्राय नमः। तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै दिव्ये कृत्ये नमो नमः। या देवी सर्वभूतेषु विष्णुमायै दिशब्दिनः नमस्तस्यै नमस्तस्यै नमस्तस्यै। या देवी सर्वभूतेषु चेतनेत्याभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्यै। ध्यानार्थे पुष्पाणि समर्पयामि नमस्करोमि। अनिर्माशक्तिकर्मेण दशोपचारपूजनेन गणेशान्तिके प्रीयतां नाम मम ओंकारः बिन्दुसंयुक्तं नित्यं ध्यायन्ति कामदा मोक्षदं चैव ओंकाराय नमो नमः। सर्वोपचारार्थे गन्धाक्षं धूपमाग्रहापयामि प्रदक्षिणीपं प्रदक्षयामि हस्ताप्रक्षालनं कुर्वन् नैवेद्यं निवेदयामि। नैवेद्यान्ते पुनराचमनीयं जलम् ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पाणिमुत्तरा जलं ऋतुकालोदभवफलं समर्पयामि। मुखवासार्थे लाजीलङ्कताम्बूलपत्रं प्रिये फलं समर्पयामि। देवायः पूजायाः पुण्यार्थे प्रदक्षिणां त्रयेते वृत्ति त्रिभुवनमभूतेनापि सुरा नकाराद्यै वर्णे त्रिभिरविदधत्रिर्नभिकृते तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदम्। ओम निर्गुण निराकार सगुण साकार भगवान ओमकाराय नमो नमः। ध्यानार्थे पुष्पाणि समर् अनेन शक्ति गम्भेन पंचोपचार पूजनेन भगवान ओमकार प्रियन्ताम्। ओम श्री महालक्ष्मी नमः, योगलक्ष्मी नमः, राजलक्ष्मी नमः, गृहलक्ष्मी नमः, सिद्धलक्ष्मीन्ये नमः, मोक्षलक्ष्मीन्ये नमः। सर्वोपचारार्थे गन्धाक्षर पुष्पाणि समर्पयामि। धूपमाग्रहापयामि प्रदक्षदीपं प्रदर्शयामि। हस्ताप्रक्षालनं पूर्वकं नैवेद्यं नैवेद्यान्ते पुनराचमनीयं जलं समर्पयामि। ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय मध्ये मध्ये पानीयमुत्तरा पोषणार्थे जलं समर्पयामि। ऋतुकालोद्भवं फलं समर्पयामि। मुखवासार्थे लादीलुङ्गताम्बूलपत्रं पुण्यफलं कृतायः पूजाया षाड्गुण्यार्थे द्रव्यलक्षणां समर्पयामि। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। ध्यानार्थे पुष्पाणि समर्पयामि। नमस्करोमि। अनिर्भा शक्तिरूपेण पञ्चोपचार श्री महालक्ष्मी प्रियन्तां नाम गं गणपतये नमः। गौर्यादि षोडशमातृकाभ्यो नमः। सर्वोपचारार्थे गन्धाक्षर धूपमाग्रहापयामि प्रदक्षदीपं प्रदर्शयामि। हस्ताप्रक्षालनं पूर्वकं नैवेद्यं निवेदयामि। नैवेद्यान्ते पुनराचमनीयं जलम् ॐ प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानीयमुत्तरा पोषणार्थे जलं समर्पयामि। ऋतुकालोद्भवं फलं समर्पयामि। मुखवासार्थे लादीलोङ् ताम्रपत्रं पुण्यफलं कृतायः पूजाया षाड्गुण्यार्थे द्रव्यदक्षिणां समर्पयामि। ब्रह्माणि कमलेन्दु सौम्यवदना महेश्वरी लीलया कौमारी रिपुदर्पदलन करी चक्रायुधा वैष्णवी बाराही घन घोर धर धर मुखी चंद्री च वज्रायुधा चामुंडा गणनाथ रुद्र सहिता रक्षन्तु नो मातरः। ध्यानार्थे पुष्पाणि समर्पयामि। नमस्करोमि। अनिर्वाशक्तिकृतेन पञ्चोपचार पूजनेन गणेश सहित गौर्यादि षोडशमातृकाः प्रियन्ताम्। ॐ श्री आदि वसुन्धरा देवताभ्यो नमः। सर्वोपचारार्थे गन्धाक्ष पुष्पाणि। धूपं आग्रहापयामि प्रदक्षदीपं प्रदर्शयामि हस्ताप्रक्षालनं पूर्वकं नैवेद्यं निवेदयामि नैवेद्यान्ते पुनराचमनीयं जलम् ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पाने उत्तरापोषणार्थे जलम् ऋतुं कालोद्भवं फलं समर्पयामि मुखवासार्थे लादिलोङ्ताम्बूलपत्रं पुङ्गे कृतायाः पूजायाः षाड्गुण्यार्थे दण्डदक्षिणां समर्पयामि। वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं देवस्वा सविता पुनातु वसोः पवित्रेण शतधारेण सुभवा श्रीश्च लक्ष्मी धृति मेधा प्रज्ञा स्वाहा सरस्वती माङ्गलेषु प्रपूज्यन्ते सद्गीता घृतं ध्यानार्थे पुष्पाणि समर्पयामि। नमस्करोमि अनिर्वाशक्ति कृपेण पञ्चोपचारपूजेन श्रियादि वसुन्धरा देवताः प्रियन्ताम्। ॐ ब्रह्मणे नमः विष्णवे नमः भगवते साम्ब सदाशिवाय नमः। सर्वोपचारार्थे गन्धाक्षरपुष्पाणि धूपम् आग्रहापयामि प्रदक्षदीपं प्रदर्शयामि हस्ताप्रक्षालनं पूर्वकं नैवेद्यं नैवेद्यान्ते पुनराचमनीयं जलं समर्पयामि। ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समान मध्ये मध्ये पानीयमुतरा पोषणार्थे जलं समर्पयामि। ऋतुकालोद्भवं फलं समर्पयामि। मुखवासार्थे लादिलोङ्गताम्बूलपत्रं पुङ्गीफलं कृतायाः पूजायाः षाड्गुण्यार्थे द्रव्यलक्षणां समर्पयामि। ब्रह्माज्ञानं प्रथमं पुरस्ताद्दिशीमतः स्वरोचो भेनावः समुदन्यापमस्याः विष्टः सतश्च योनिमस्तश्च विवाज्यनमाद्यस्य न वयाद्यतरता शार्तेष्वभिज्ञा स्वरात् तेने ब्रह्महृदाय आदिकवये मुह्यन्ते यत्सूरयः तेजो वारि मृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं कटवाङ्गं च सितं सितं च वृषभं कर्णे सिते गङ्गाफेनसितं जटापयसितं चन्द्रसितो मूर्धनि सोऽयं सर्वसितं ददातु वैभवः पापक्षय शङ्करः। यस्याङ्गे च विभाति भूधरसुता देवापदा मस्तके भाले बालेन्दुगले च गरलं यस्योरसि व्यालराट् सोऽयं भूतिविभूषणासुरवरः सर्वाधिपः सर्वदः शर्वः सर्वगतः शिव शशिनिभं श्रीशङ्करः पातु माम्। देवाधिदेव कैलासाधिपति आशुतोष भगवान साम्ब सदाशिवाय नमः। ध्यानार्थे पुष्पाणि समर्पयामि। नमस्करोमि अनिरपा शक्तिकृपेण पञ्चोपचार पूर्वेण ब्रह्मा विष्णु महेश्वराः प्रियन्तां नाम ज्ञाता ज्ञातमण्डलाधिष्ठात्री समस्त देवताभ्यो नमः। सर्वोपचारार्थे गन्धाक्ष पुष्पाणि समर्पयामि। नमस्करोमि शं शक्राय नमः। वास्तुपीठ पूजनम्। ॐ वास्तोष्पतये प्रतिजानि अस्मान् स्वावेशो अनयो भवानः जत्ते महिपति तन्नो सुखस्व शन्नो भवाधिपते शञ्चतुपदे वासुपुरुषाय महाध्यानादपुष्पाणि समर्पयामि। ॐ पाद्योत्पाद्यमस्त्युवर्गं मुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नानं जलं समर्पयामि। सकलपूजनादिगन्धापुष्पाणि समर्पयामि। धूपं आघ्रापयामि। प्रदक्षिणदीपं प्रदर्शयामि। हस्तप्रक्षालनं पूर्वकं नैवेद्यं निवेदयामि। नैवेद्यान्तिमं जलं समर्पयामि। ॐ प्राणाय अपानाय ज्ञानाय उदानाय समानाय मध्ये मध्ये पाणिमित्रापोषणाय समर्पयामि। ऋतो कालोभवं फलं समर्पयामि। उपवासार्थे लादिलं समर्पयामि। समर्पयामि। कृताया पूजाया साकुण्यादि दक्षिणां। समर्पयामि। ध्यानान् पुष्पाणि समर्पयामि। नमस्करोमि। अनिदाशक्तिगतेन पञ्चोपचारभूषणेन शिविन्यादिवासुमङ्गलदेवताः प्रियन्तान् नमः। नमो सर्वेभ्यो जय केशवते मनोजेन्द्रषे जय दिविदेभ्यः सर्वेभ्यो नमः पुरुषाय नमः। ध्यानान् पुष्पाणि समर्पयामि। पाद्योत्पाद्यमस्य वर्गमुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नानं जलं समर्पयामि। सकलभोजनारङ्गौषपाणि समर्पयामि। धूपं आघ्रापयामि। प्रदक्षदीपं दर्शयामि। हस्तप्रक्षालनं पूर्वकं नैवेद्यं निवेद्यामि। नैवेद्यान्तराचमनीयं जलं समर्पयामि। ॐ स्वादिष्टया मदिष्टया भवससो मधारया हिन्दाय पादवे सुतः। नैवेद्यं निवेद्यामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। प्राणाय अपानाय ज्ञानाय उदानाय समानाय मध्ये मध्ये पानोत्तरापोषणादिजलं समर्पयामि। ऋतुकालगों फलं समर्पयामि। मुखवासादेरादिलौक्तामृतं फलं समर्पयामि। पूजाया पूजाया साधुण्यादि दक्षिणां समर्पयामि। ॐ नवकुलाविद्महे विशिदन्ताय धीमहि तन्नो सर्पः प्रचोदयात्। ध्यानात् पुष्पाणि समर्पयामि। नमस्करोमि। अनिदाशक्तिगतेन पञ्चोपचारभोजनेन प्रधानवासपुरुषदेवताः प्रियतान् नमः। शमशक्राय नमः। ॐ महिस्पशमवितन्नमस्माद्वेष्वापुरहेतारकमनेः हेमेनवधामर्थम् अमर्थं वेष्वादलं क्षेत्रविद्याय देवाः अचलादीक्षितवा देवता नमः। ध्यानात् पुष्पाणि समर्पयामि। पाद्योत्पाद्यम् अस्थिवर्गमुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नानं जलं समर्पयामि। सकलभोजनादिकौषपाणि समर्पयामि। धूपं आघ्रापयामि। प्रदक्षदीपं दर्शयामि। हस्तप्रक्षालनं पूर्वकं नैवेद्यं निवेद्यामि। नैवेद्यान्तराचमनीयं जलं समर्पयामि। प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानोत्तराघोषणादिजलं समर्पयामि। ऋतुकालभवं फलं समर्पयामि। मुखवासादेरादिलं ताम्रत्वभोगिफलं समर्पयामि। पिताया पूजाया सात्पुण्यादि दक्षिणां समर्पयामि। ध्यानात् पुष्पाणि समर्पयामि। नमस्करोमि। अन्यथा शक्तिगतेन पञ्चोपचारभूषणेन अचलादिक्षेत्रपालदेवताः प्रियन्तान् नमः। ॐ जय भूतानामधिपतयो विशिखासः कपदिनः देखाकुसहस्रयोजनेव धन्वानरसे। प्रधानक्षेत्रपालाय नमः। ध्यानात् पुष्पाणि समर्पयामि। सकलभोजनादिगन्धाजपाणि समर्पयामि। धूपं आघ्रापयामि। प्रदक्षिणं दर्शयामि। हस्तप्रक्षालनं पूर्वकं नैवेद्यं निवेद्यामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानोत्तराभोजनादिजलं समर्पयामि। ऋतुकालभुवं फलं समर्पयामि। उपवासार्थे राजयोक्तामृतं पुण्यफलं समर्पयामि। पिताया पूजाया साधुपुण्यार्थे जपदक्षिणां समर्पयामि। ध्यानापुष्पाणि समर्पयामि। नमस्करोमि। अनेकाशक्तिगतेन पञ्चोपचारभूषणेन प्रधानक्षेत्रपालदेवताः प्रियतान् नमः। शमशक्राय नमः। ग्रहपीठपूजनम्। ॐ ब्रह्मा मुरारी सुकुलान्तकारी भानुशशिवसुतोपदश्च गुरुशुक्रशनिराहुकेतवा सर्वे ग्रह शान्तिकलाभवन्तु। सूर्यादिदेवता गुणमादिदेवता गुणपत्यादिदेवता नमः। सर्वोपचारादिनौषमाणि समर्पयामि। धूपं आघ्रापयामि। प्रदक्षदीपं दर्शयामि। हस्तप्रक्षालनं पूर्वकं नैवेद्यं निवेद्यामि। नैवेद्यान्तिराचमनं जलं समर्पयामि। यो प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानोत्तराभूषणादिजलं समर्पयामि। हृदोकालभुवं फलं समर्पयामि। मुखवासार्तेलादिलौङ्गामृतं भोगिफलं समर्पयामि। कृताया पूजाया साधुपुण्यार्थे जप्यदक्षिणां समर्पयामि। ध्यानात् पुष्पाणि समर्पयामि। नमस्करोमि। अन्यथाशक्तिगतेन पञ्चोपचारपूर्णेन सूर्यादिनवग्रहदेवताः प्रियन्तान् नमः। ॐ आकर्षणेन रजसा वर्तमानो निवेशयन्नमतं वर्धयञ्च हिरण्यहीनसवितारतेन देवो जातिभुवनान् पश्यन्। ॐ पाद्योत्पाद्यमस्ति अर्घ्यमुखे आचमनं जलं समर्पयामि सर्वोपचारागन्धपुष्पाणि समर्पयामि धूपं आघ्रापयामि प्रदक्षदीपं दर्शयामि हस्तप्रक्षालनं पूर्वकं निवेद्यं निवेद्यामि निवेद्यान्ते आचमनं जलं समर्पयामि ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानत्र भूषणादि जलं समर्पयामि हृदौ कालभवं फलं समर्पयामि उपवासार्थे लादिलं ताम्रपत्रं पूगीफलं समर्पयामि कृताया पूजाया साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि ध्यानार्थ पुष्पाणि समर्पयामि नमस्करोमि अन्यथा शक्तिगतेन पञ्चोपचार पूजनेन प्रधान नवग्रहस्य स्वदेवतः प्रियतां नमः। शं शंकराय नमः। ॐ ग्रह ऊर्जा हुतयोऽभ्यन्तरपरामतिं मादेकामिष प्रियाणां वोहमिखमूर्जगो समग्रभामुपयामगहेतु सिन्दाय त्वा जुष्टं गृह्णामेकतेजो निर्हिन्दाय त्वा जुषदमं मा ध्यानादुष्पाणि समर्पयामि दिव्यादिचतुष्षष्टियोगिनिभ्यो नमो नमः। सकलभूषणाथे सर्वोपचारादिगन्धपुष्पाणि समर्पयामि धूपं आघ्रापयामि प्रदक्षदीपं दर्शयामि हस्तप्रक्षालनं पूर्वकं निवेद्यं निवेद्यामि निवेद्यान्तिमाचमनीयं जलं समर्पयामि प्राणाय अपानाय व्यानाय उदानाय समानाय मध्ये मध्ये पाणिमुद्राभूषणादि जलं समर्पयामि ऋतुकालभुवं फलं समर्पयामि मुखवासार्थे लादिलं ताम्रवृत्तं पूगीफलं समर्पयामि हिताया पूजाया साधुपुण्याय दक्षिणां ध्यानादपुष्पाणि समर्पयामि नमस्करोमि अन्यथा शक्तिगतेन पञ्चोपचारपूर्णेन दिव्यादिचतुष्षष्टियोगिन्याः प्रियन्तां नमः। ॐ जोगे जोगे तव सरं वाजी वाजी हवामहे सखाय इन्द्रमोदये चतुष्षष्टियोगिनिभ्यो नमो नमः। सर्वोपचारागन्धापुष्पाणि समर्पयामि धूपं आघ्रापयामि प्रदक्षदीपं दर्शयामि हस्तप्रक्षालनं पूर्वकं निवेद्यं निवेद्यामि निवेद्यान्तिराचमनीयं जलं समर्पयामि ॐ प्राणाय अपानाय व्यानाय उदानाय समानाय मध्ये मध्ये पाणिमुद्राभूषणादि जलं समर्पयामि दुर्कालभवं फलं समर्पयामि उपवासार्थे लादिलं ताम्रवत्तं पूगीफलं समर्पयामि हिताया पूजाया साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि ध्यानादपुष्पाणि समर्पयामि नमस्करोमि अन्यथा शक्तिकरेण पञ्चोपचारपूर्णेन प्रधान योगिन्यः प्रियतां नमः। शमशक्राय नमः। प्रधान पीठ पूजनम्। ॐ ब्रह्मज्ञानं प्रथमं पुरस्तादुषेमतः सुरोचोवेनावः समदनीयापमासृष्टाः शतस्य जन्मशिवः सर्वतोभद्राधिष्ठाति ब्रह्मादि समस्त देवताभ्यो नमः। सर्वोपचारादिगन्धापुष्पाणि समर्पयामि पाद्योत्पाद्यमस्ति वर्गमुखे आचमनीयं जलं समर्पयामि सर्वाङ्गे सुस्नानं जलं समर्पयामि धूपं आघ्रापयामि प्रदक्षदीपं दर्शयामि हस्तप्रक्षालनं पूर्वकं निवेद्यं निवेद्यामि निवेद्यान्ते पुनराचमनीयं जलं समर्पयामि प्राणाय अपानाय व्यानाय उदानाय समानाय मध्ये मध्ये पानोत्तराभूषणादि जलं समर्पयामि ऋतुकालभवं फलं समर्पयामि उपवासार्थे लादिलं ताम्रवत्तं पूगीफलं समर्पयामि हिताया पूजाया साधुपुण्यार्थे द्रव्यदक्षिणां समर्पयामि ध्यानादि पुष्पाणि समर्पयामि नमस्करोमि यथाशक्तिगतेन पञ्चोपचारपूर्णेन सर्वतोपदेवताः प्रियन्तां नमः। ॐ नागादीश्वरविश्वरामणिमनो तंसरत्नावली भास्वद्देहरतां दिवाकर्णिकां नेत्रसयोद्भासितां मालाकुम्भकपालिं जगलां चन्दाशूलापरां सर्वाङ्गेश्वरभैरवां तनयां पद्मावतीं चिन्तये महाकाली महालक्ष्मी महारति त्रिगुणात्मिका दुर्गाभ्ये नमो नमः। ध्यानपुष्पाणि समर्पयामि भगवत्युपद्रवणि संस्थापये। गुरुपीठाय नमः, ॐ गुरुपीठाय नमः, ॐ गामपीठाय नमः, ॐ उड्डियानपीठाय नमः, मां मातृपीठाय नमः, चन्द्रन्द्रपीठाय नमः, ॐ गोहल्लापुरपीठाय नमः, ॐ पुण्यगिरिपीठाय नमः, ॐ सौहागपीठाय नमः, ॐ गोहल्लागिरिपीठाय नमः, ॐ कामरूपीपीठाय नमः। गुरुवे नमः, परम गुरुवे नमः, परमेष्टि गुरुवे नमः, गुरुपङ्कजाय नमः, मातापितृभ्यां नमः, सुमन्यो नारद सनकव्यासादिभ्यो नमः, गं गणपतये नमः, गं दुर्गायै नमः, सं सरस्वती नमः, शं केतुपादाय नमः, ॐ मण्डुकाय नमः, आमदाशक्तये नमः, ॐ घोरप्रगत्ये नमः, आं कालाग्निरुद्राय नमः, आमादिगुरुमाय नमः, अमनन्ताय नमः, आमादिबलाय नमः, प्रप्रतिभ्ये नमः, अम अमृताननाय नमः, रमरत्नदीपाय नमः, अमहेन्द्रगुरवे नमः, नम नन्नोनाद्याय नमः, कं कल्वृक्षाय नमः, मम मणिभूतनाय नमः, जं दिव्यमण्डपाय नमः, संस्वर्णवेदिकाय नमः, रमरत्नसिंहासनाय नमः, दं धर्माय नमः, ज्ञान ज्ञानाय नमः, वैं वैराग्याय नमः, ऐं ऐश्वर्याय नमः, अम अनेश्वर्याय नमः, ॐ संसत्त्वाय नमः, परं प्रबोधात्मने नमः, रमरजसे नमः, तं तमसे नमः, मम मोहात्मने नमः, तं प्रभावप्रकृतात्मने नमः, सं सोममण्डलाय नमः, सुरसूर्यमण्डलाय नमः, वं वह्निमण्डलाय नमः, मम मायातत्त्वाय नमः, विद्यातत्त्वाय नमः, शम शिवतत्त्वाय नमः, ब्रह्मणे नमः, मम महेश्वराय नमः, आमात्मने नमः, अमन्त्रात्मने नमः, तं प्रभात्मने नमः, जं जीवात्मने नमः, यं ज्ञानात्मने नमः, तं गन्धाय नमः, नम नीलाय नमः, तं पद्माय नमः, मम महापद्माय नमः, ॐ नग्नेभ्यो नमः, तं केसरेभ्यो नमः, तं कर्णिकाय नमः, नन्दाय नमः, भगवत्यै नमः, रक्तदन्तिकाय नमः, शाकम्भल्ये नमः, दुर्गाय नमः, भीमाय नमः, कालिकाय नमः, शिवदूत्यै नमः, शक्तिशैलपीठस्थ देवताभ्यो नमः, सर्वोपचारात् गन्धौषपाणि समर्पयामि। यन्तस्य देवताभ्यो नमः, गुरुवे नमः, परात्पर गुरुवे नमः, परमेष्टि गुरुवे नमः, गुरुपङ्क्तये नमः, ऐं हृदयाय नमः, ह्रीं शिरसे नमः, क्लीं शिखाय नमः, चामुण्डा कवचाय नमः, विच्चे नेत्रत्रयाय नमः, ऐं ह्रीं क्लीं चामुण्डाय नमः, स्वर्या विधात्रे नमः, श्रिया वैष्णवे नमः, उमया सा शिवाय नमः, ॐ सिंहाय नमः, ॐ महिषाय नमः, ऐं नन्दजाय नमः, ह्रीं रक्तदन्तिकाय नमः, ह्रीं शाकम्भर्ये नमः, गं दुर्गाय नमः, ॐ भीमाय नमः, ह्रीं ब्राह्मण्ये नमः, ऐं ब्राह्म्ये नमः, ह्रीं माहेश्वर्ये नमः, ह्रीं गौमान्ये नमः, ह्रीं वैष्णव्ये नमः, ॐ वाराह्यै नमः, ॐ नारसिंहे नमः, लं ऐन्द्रे नमः, स्मैं चामुण्डायै नमः, गं विष्णुमायाय नमः, चं चेतनाय नमः, गं बुद्धि नमः, निं निद्रायै नमः, क्षुं क्षुधायै नमः, छां छायायै नमः, शं शक्तये नमः, यं दक्षिणाय नमः, शां शान्त्यै नमः, जां जात्यै नमः, लं लज्जाय नमः, शां शान्त्यै नमः, शं श्रद्धाय नमः, कां कान्त्यै नमः, लं लक्ष्मी नमः, धृं धृत्यै नमः, भृं भृत्यै नमः, क्षुं क्षुत्यै नमः, श्रीशक्त्यै नमः, दं दयायै नमः, त्वं तुष्ट्यै नमः, त्वं पुष्ट्यै नमः, मां मातृभ्यो नमः, भ्रां भ्रान्त्यै नमः, गं गणपतये नमः, क्षं क्षितपादाय नमः, बं बटुकाय नमः, यां योगिन्यै नमः, ॐ इन्द्राय नमः, अग्नये नमः, यमाय नमः, दैत्ये नमः, वरुणाय नमः, वायवे नमः, सोमाय नमः, ईशानाय नमः, ब्रह्मणे नमः, अनन्ताय नमः, वज्राय नमः, शक्तये नमः, दण्डाय नमः, खड्गाय नमः, पाशाय नमः, अंकुशाय नमः, गदाय नमः, त्रिशूलाय नमः, पद्माय नमः, चक्राय नमः, वज्रहस्तागदारुणकादम्रदिव्ये नमः, शक्तिहस्ताय जवानलुगादिभ्ये नमः, दण्डहस्तामेषारुणकरालिदिभ्ये नमः, खड्गहस्ताय शवमानक्ताक्षिदिभ्ये नमः, पाशहस्तामकरवान श्वेताक्षिदिभ्ये नमः, अंकुशहस्तामकरवान हरिताक्षिदिभ्ये नमः, गदाहस्ताय सिंहयक्षिणीदिभ्ये नमः, शूलहस्तावशमाने कालीदिभ्ये नमः, पद्महस्ताय हंसवानाय सुजिष्ठादिभ्ये नमः, चक्रहस्ताय सर्वानाय सर्पाकीदिभ्ये नमः, सर्वोपचारात् नमस्करोमि। भगवतो स्नानिपातेनाय स्नानम्। गुरु भाई, आइए। परिक्रमा ओम श्री महाकाली महालक्ष्मी महासरस्वती गुणात्मिका दुर्गायै नमो नमः। हरि भुवनेश्वरी नमः। ओम पाद्योत्सार्जमस्तु अग्निमुखे आत्मजलं समर्पयामि सर्वांगेषु स्नानं जलं समर्पयामि भयस्नानं। ओम पयः पृथिव्यां पयः गरे गोपयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः हरिशः सन्ति मह्यं कामधेनु समुद्भूतं सर्वेषां जीवनं बलं पावनं यज्ञे दुष्टपयस्नानात्मविदं तन्नो देवी ऋषयः भगवन्तु वेदाय। ओम दधिग्रामणो कारिकञ्चुष्णस्वस्तिवारिणः सुरभिनामुकाग्रहणम् पयसस्तु समुद्भूतं मधुराणं शशिप्रभं दद्यानितं मया देवी स्नानात्मपदिगीतां घृतं निगचे घृतमसजो निगचे शितो घृतमसदाः वहमार्य स्वाहा घृतं विभोक्ष्यं नवनीतसमुत्पन्न सर्वसन्तोषकालकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं प्रतिगीयताम्। ॐ कदुपाता हिताय देवदुर्हन्ति सेन्दवा आदिर्नः सन्तो हरिः मधुमतो मधुमत्वाशिलको मधुज्योत्स्नाभिता मधुमानो वनस्पति मधुमानसु सूर्यः माधुर्यकाहो तदुपुष्पस्मद्भूतं सुस्वादु मधुरं मधु एतपुष्टिकरं दिव्यं स्नानात्मजनीयताम्। ॐ अपाकुलसमुद्वयसगुं सूर्ये सन्तगुं समाहि अपाकुलसुसुसम्भो गृहणामचमोपयामि गृहीतो चिन्तादर्शङ्गणा ज्योतिर्जातशुभः पञ्चरथ्यः सरस्वती अभियतिसोतसः सरस्वती पञ्चदासो देशे भवत्सरिता पयोदधिकृतं केवलदुर्गशुरागं पञ्चामृतमयानि स्नानार्थमधिगीयताम्। ॐ शुद्धबालः शुद्धबालो मणिबालसाक्षिणः चेतः चेतः पूर्णश्रेद्रावशूलः गणनाजात अवरुत्तालोक्ताङ्गो रूपाः पाजन्याः। ॐ हिरण्यवर्णां हरिणि सुवर्णसहस्रां चन्द्रायणं जातवेदो मावः तामावचाश्रेयोक्षीणवानि यस्तायनं विद्येर्गावशपुरुषाणाम् आशपूरामृतमध्यामस्तारभोगं श्रियं देवं बहुवे श्रीमादेवीं कांसोस्ताहनं कालां मार्गाञ्जलिर्तादभयन्तीं पदवेशदापदां कामयोपवेश्यं चन्द्रामवासामस्तादरन्ति लोके देवष्टावतारां तामलविशरणकोटि लक्ष्मीं कृष्णमहमणे आदित्यवर्णे रसोरिजातो तस्य बलानुसानन्दव्यायालक्ष्मीः उभयमां देवताविष्टशरणाः प्रादुर्भूतोऽस्मिन् क्षुद्रिवासमलां ज्येष्ठालक्ष्मीनाश्रयाम्यहम् अभूतिमसमर्थञ्च सर्वान्निर्णयात् गन्धर्वाणां ईश्वरभूतानां काम्योपवेश्यं मनसा कामाभूतिवासत्यपशुमहि पशूनां पुण्यसमेषि शरणाः कल्पनाभूतामय संभवकर्तमां शिववासिने पुरीमातमपदमान्यम् आपास्य चतुसन्धानचक्रीतवस्मे गृहे निचा देवी मातरं शिववासिने पुरी आर्धा पुष्करिणी पुष्टिपिङ्गलापदमान्यं चन्द्राहिरण्यचुक्याद्वेदो मावः आर्धान्याकर्णिकस्य स्वर्णा हिरण्यमाल्यं सूर्यां हिरण्यवैकसञ्जातवेदो मावः तामावह जातवेदो भावनं यस्ताहिनं भूतं काहूनास्तुष्टां विद्यं पुरुषाणां यः श्रीमयतो भूत्वा दुह्यादाचमन्वः सूक्तं मनसर्चञ्चाशिकामसर्वन्वीर। हरिः ओम महादिव्ये विद्महे सर्वशक्तिश धीमहि तन्नो दुर्गे प्रचोदयात्। महाभिषेकं समर्पयामि। श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाय वाभ्यै नमो नमः। महाभिषेकं समर्पयामि। शुद्धवस्त्रे परिपूज्य स्वासने स्वपीठोपरि संस्थाप्य सम्पूजयेत्। Thank you. कमनीय तपनीय पादुके सविलात्मकपदद्वयं कृपया देवी तयोर्नियतां चरणयोः पादुके समर्पयामि। हरे भुवनेश्वरी नमो नमः। ॐ सुजातो ज्योतिभासः शर्मकरोतं सत्त्वः वासो अग्निश्वरो प्रगु संवस्व विभावसो यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यस्य पुरस्तात् आयुष्यमग्रं पदमुञ्चशुभ्रं यज्ञोपवीतं परमस्तु तेज यज्ञोपवीतमसि यज्ञस्य त्वा यज्ञोपवीतेनो पहन्यामि। ॐ उपास्मै गायता नरः पवमानाय हिन्दवे अभिदेवान् यक्षति पट्टकूलयुगं देवी कञ्चुकेन सुवर्णितं परिदेयुगमर्ता दुर्गे दुर्गतिनाशिनी भुवनेश्वरी नमः। अलङ्कारां बहुभिर्दूपे सादरं धूपयित्वा भगवति तव गीताङ्गिदेमादयित्वा सुरभिरन्दे चम्पके शापयित्वा जडते कनकसूत्रे सूर्यं प्रेषयामि सौमिराञ्जनं समर्पयामि। मा अलङ्कारां कङ्कणं माणिक्यमुकुटामणिखण्डयुक्ते सुवर्णकाये च संस्कृते एकिङ्किणि सुनिते सुवर्णे मया विहान कङ्कणे कर्णभूषणं ययोषुभान्या खचितानि माता माणिखण्डाशोभितानि ताटङ्कयुगमे कनकसुगत्वा मया देवी गृहाण चैते हार माता सुदर्शनमणिमुक्तिकाभि गतं मनोज्ञं कलकण्ठभूषणं मयेव कण्ठे तव देवजागतं ग्रीवयुगं नाम गृहाण भूषणं। हरिं भुवनेश्वरी नमः। अङ्गदम् अङ्गुल्यकं समर्पयामि, कटिभूषणं समर्पयामि, नूपुरं समर्पयामि, मुकुटं समर्पयामि। हरिं भुवनेश्वरी नमः। सौभाग्यसूत्रं समर्पयामि, हरिद्रां कुङ्कुमं कज्जलं समर्पयामि, सिन्दूरं समर्पयामि, सर्वालङ्कारान् समर्पयामि। हरिं भुवनेश्वरी नमः। हरिं भुवनेश्वरी नमो नमः। त्वां गन्धर्वाः गणस्वामिन्द्रस्वामी यद्वतिः त्वामोखरे सोमो राजा विद्वा यक्षमानमुच्यत अगन्धद्वारां दुरादृष्टां नित्यपुष्टां करीषिणीं ईश्वरभूतानां तामिहोपवेश्याम् अक्षण्णमीमदङ्कहयवप्रियानुगत अस्तोकतस्वमानवो विप्रानुषया मतीतो जानन्दते हरि औषधीः पतिमर्धं भगवतीः वसुवरीः अश्वाइव सहितवरी विरुद्धः पारश्वः मायादीनि सुगन्धीनि मालत्यानि मयादानि पुष्पाणि पूजातमदिमीयताम् मन्दारपारिजातादि पाटलीकेतकानि च जातजन्मपुष्पाणि गृहाणि मानुशोभने पद्मशङ्करपुष्पादि शतपत्रयुतां पुष्पमालां प्रयच्छामि। गृहाण तं सुरेश्वरी हरीं भुवनेश्वरी नमः। हरीं भुवनेश्वरी नमः। हरीं भुवनेश्वरी नमः। पुष्पपुष्पमालां समर्पयामि। ॐ काण्डा काण्डा परो हन्ति परुकः परुकस्परि हेवानो दुर्वे। कदलसाक्षेण जपेन च नमो मेदिने च कवचने च नमो वर्मणे रोदने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च ऐरिव भोग्यैः परजेति बाहुं ध्यायायेति परिपादमानः सकलशुभाभरणवान् पुमागो सम्परिपादुष्वतः चन्द्रकञ्जनामहे सुगन्धिं प्रचोदरं हरि भुवनेश्वरी नमो नमः। हरि भुवनेश्वरी नमो नमः। ओम दुर्गायै नमः। पादौ पूजयामि। महाकाल्यै नमः। गुरुभो पूजयामि। मंगलायै नमः। चरणद्वयं पूजयामि। कात्यायनी नमः। हृद्वयं पूजयामि। वज्रकाली नमः। कटिं पूजयामि। कमलवासिन्यै नमः। नाभिं पूजयामि। शिवायै नमः। उदरं पूजयामि। क्षमायै नमः। हृदयं पूजयामि। कौमार्यै नमः। स्तनौ पूजयामि। उमायै नमः। हस्तौ पूजयामि। महागौर्यै नमः। दक्षिणबाहुं पूजयामि। वैष्णव्यै नमः। वामबाहुं पूजयामि। रमायै नमः। स्कन्धौ पूजयामि। स्कन्दमात्रे नमः। कण्ठं पूजयामि। महिषासुरमर्दन्यै नमः। नेत्रे पूजयामि। सिंहवाहिन्यै नमः। मुखं पूजयामि। माहेश्वर्यै नमः। शिरः पूजयामि। कात्यायन्यै नमः। सर्वाङ्गं पूजयामि। धूपं दीपं ॐ धूरति धूर्वधूर्वन्दं धूर्वदं धूर्वां धूर्वति धूर्वजं द्वयं धूर्वामः देवानामतिवन्दितमगं सतितमं कवितमं कृतमं देवहोतमं अश्वस्यत्वासनः सकनाधूपया जीवितने पृथिव्याः त्वामकर्त्वाधीने अश्वस्यत्वासनः सकनाधूपयामि मखाय त्वामकर्त्वाशिष्णे स्वसदासनाधूपयामि जीवितने पृथिव्याः मखाय त्वामकर्त्वाशिष्णे मखाय त्वामकर्त्वाशिष्णे मखाय त्वामकर्त्वाशिष्णे दशाङ्गा गुग्गलं धूपं चन्दनागरुसंयुतं स्मृतं मया भक्त्या महादेवी पत्नीहरां हरिं भुवनेश्वरी नमः। धूपं मा घ्रापयामि। हरिं भुवनेश्वरी नमः। हरिं भुवनेश्वरी नमो नमः। ॐ चन्द्रमापसन्तरातु वर्णो धावदेवी रैतिचन्दं बहुलेयं हरिरेति कलिकरदा धूपं मा घ्रापयामि। प्रदक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं निवेद्यामि। ॐ नाभ्याहातेनन्तरिक्षगोशेषणोऽभ्यो समवतसामृजां भूवृतितः श्रोतार्वा लोकान् स्वादिष्टया मदिष्टया भवतोमधारया इन्द्राय पातविस्तः। ॐ प्राणाय अपानाय ध्यानाय उदानाय समानाय मध्ये मध्ये पात्राभूषणम् अगोंशुनाथे यज्ञोंशुः वचसा परुगा परुः गन्धस्ते सोमगौतमदायसु अच्युतः। ॐ जाः परिनिर्जाफलां वाचाचपुनिः प्रियपदे वसुतास्थानो मुञ्जन्तगुंवसः उत्तसमासदवतसुरन्यतः पर्णन्नवीरन्वतादि प्रकटिनः शीलसमक्षा हरिणसमाहु उपस्तुत्य महिजातन्ति हर्वन्ना मुखवासार्दिलालिनं दम्वन्तं तोकिफलं समर्पयामि। ॐ चतदं चत्परादानं चतुर्भूतं जासदक्षिणाः तदग्निवैश्वकर्मणः सर्वदेवी गुरुदत्ता हिताया पूजाया सार्वण्याते जपदक्षिणां समर्पयामि। हरिं भुवनेश्वरी नमः। हरिं भुवनेश्वरी नमो नमः। छत्रं छत्रं देवी जगद्धाति धर्ममात प्रणाशनं गृहाण हि महामाये सौभाग्यं श्रोता गुरु चामरं चामरं हि महामाये चमनिपुच्छनिवृदं गृहीत्वा पापराशिना खण्डनं सर्वदा गुरु दर्पणं दर्पणं विमलं नम्य शुद्धब्रह्मप्रदायकम् आत्मब्रह्मदर्शार्थं समर्पयामि महेश्वरीं तालवृत्तं रूपेण दण्डेन युतेन शब्दे युक्तेन वैरोप्येन बालरविद्योतिबिन्दु किरीटा तुङ्गकुचानयनत्रययुक्ता स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवने। भुवनेश्वरी नमः। श्री महाकाली महालक्ष्मी महारुद्रे त्रिगुणात्मिका नमः। ध्यानपुष्पाणि समर्पयामि। ॐ इदगो हविः भजनं मे असुर वीरगो दुर्गण आत्मधनि प्रजाधनि पशुधनि रोगधन्यभयधनि अग्निः प्रजां बहुलां करोत्वन्नं प्रयोरेतो अस्मान् सुदत्ता आनाति पातिबगुरज पितुरप्राहि दिवः सदा गुंसबृहदिविदितद आसीनं वदते तमः कलविकल्पसम्भूतं कर्पूरेण परिविदम् आनातिक्यम् अहं कुर्वश्यामि मृदुमा आनातिक्यं समर्पयामि। हरिः ओं महादिव्ये चतुमहे श्मशानवासिन्ये धीमहि तन्नो काली प्रचोदयात्। हरिः ओं महादिव्ये चतुमहे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ओं महादिव्ये चतुमहे वाग्वादिन्यै च धीमहि तन्नो सरस्वती प्रचोदयात्। नानासुगन्धपुष्पाणि कालोद्भवानि च पुष्पाणि दत्तं विहाणा परमेश्वरी महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका दुर्गाभ्ये नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि। पदे पदीया परिपूजकेभ्यः सद्यो समेताभिलङ्कदातु तं सर्वपापाक्षयहेतुभूतां प्रदक्षिणां देवनितः करोमि। नमः सर्वाणि तार्थार्गदाधारेतवे साष्टाङ्गुह्यं प्रणामस्तु द्वे मया कृता साष्टाङ्गनमस्कारान् समर्पयामि। बोलो जगदम्बा महामाया की, सद्गुरुदेव भगवान की, महादेव भगवान की, यज्ञनारायण भगवान की, ब्रह्मलीन पूज्य स्वामी जी महाराज की नमस्करोमि। अन्यथा च प्रतिगतेन राजोपचार पूजनेन श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाः दुर्गादेव्याः प्रियन्तां नमः। नमस्करोमि। शं शक्राय नमः। ह्रीं भुवनेश्वरी नमः। ॐ सिन्दूरारुणविग्रहामिनयनामाणिक्यमोधिस्फुरत् तारानायकशेखरासुमुखी मापीनवक्षोरुहां पाणिभ्यामलिपुनरत्नशुकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थचरणां ध्यायेत्परामम्बिकां। ह्रीं भुवनेश्वरी नमः। ध्यानादुष्पाणि समर्पयामि। पाद्योत्पाद्यमस्ति वर्गमुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नान्यं जलं समर्पयामि। सकलभूषणादिगन्धाशुपाणि समर्पयामि। गन्धत्वानां दुरादष्टानित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवेश्रियां दूरसि दुर्वदुर्वन्तं दुर्वतं जोस्मान् दुर्वतिदं दुर्वतं वयं दुर्वामः देवानामसि पण्डितमघोषितमं पपितमंशं देवहूतमं मा धूपं मा घ्रापयामि लक्ष्मीं दर्शयामि हस्तोपक्षाल्यभृगं निवेद्यं स्वादिष्टयामदृशयामदसोमधारया हिन्दाय पातवेशुतः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पाणिवन्दनाभूषणादिजलं समर्पयामि। ऋतुकालभुवं फलं समर्पयामि। मुखवासार्थे लालिलं ताम्रवत्तां भोगिफलं समर्पयामि। कृताया पूजाया साधुपुण्यार्थे जपदक्षिणां समर्पयामि। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। स्वादिष्टयामदृशयामसोमधारया हिन्दाय पातवेशुतः जद्दतं जत्परादानं जद्भूतं चादक्षिणाः तदग्निर्वैश्वकर्मणः सर्वदेवेकु नो दधत्ता। ह्रीं भुवनेश्वरी नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ध्यानादुष्पाणि समर्पयामि। नमस्करोमि। अन्यथा शक्तिगतेन पञ्चोपचारभोजनेन भगवती मां दुर्गादेव्यः प्रियतां नमः। नमस्करोमि। ॐ वेदान्तनाथाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। ह्रीं भुवनेश्वर्यै नमो नमः। श्वेतवर्णा समुदिष्टा कोशिवस्नादा श्वेतेर्लेपने पुष्पैरलङ्कारितभूषिता आदित्यमण्डलस्था च ब्रह्मलोकगता त्वा अक्षसूत्रधरा देवी पद्मासनागता शुभा। ध्यानात् पुष्पाणि समर्पयामि। पाद्योत्पाद्यं हस्त्योर्घ्यमुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे सुस्नान्यं जलं समर्पयामि। ॐ गन्धद्वारां दुरालष्टां नित्यपुष्टां गिरीशिनीं ईश्वरीं सर्वभूतानां तामिहोपहव्यश्रियं ह्रीं भुवनेश्वर्यै नमो नमः। धूपम् आघ्रापयामि, प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनम् अग्निर्ज्योतिघा ज्योतिकमानगमो वर्चा वर्चस्वाना सहस्रदासी सहस्रायत्वारीं भुवनेश्वरी नमः नमो नमः। हस्तोपक्षाल्य स्वादिष्टया मदश्रिया भवसु सोमधारया इन्द्राय पातवे सुतः प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानत्रापोषणात् जलं समर्पयामि। ह्रीं भुवनेश्वर्यै नमो नमः। भगवती गायत्र्यै नमो नमः। सर्वोपचाराणि समर्पयामि। नमस्करोमि। अन्यथा शक्तिगतेन पञ्चोपचारभोजनेन भगवती महागायत्रीभ्यः प्रियतां नमः। नमः सर्वाणि तारतर्गताधारितवे साष्टाङ्गुह्यं प्रणामस्तु दिनत्वेन मया कृता। नमस्करोमि। ॐ अग्निर्ज्योतिघा ज्योतिकमानकमो वर्चा वर्चस्वान् सहस्रदासी सहस्राय ह्रीं भुवनेश्वरी नमो नमः। सकलभूषणानि समर्पयामि। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं ॐ ध्यानापुष्पाणि समर्पयामि। नमस्करोमि। देशकालो संकीर्त्य क्रियमाणस्तस्मिन् षट्चण्डीया कर्मणि श्रीमती भगवद्गीताकर्मणि स्थानदासृत्यर्घ्यं श्री महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका दुर्गादिभ्यः प्रसन्नाथं वसन्तिन्दाभ्यः अष्टमी पर्यन्तम् इयं नारिकेलबलिं च अहं करिष्ये। नारिकेलबलाय नमः। सकलभूषणानन्दपुष्पाणि समर्पयामि। नमो देवे महादेवे शिवाय सुतं नमः। नमः भगवते वज्राय नियता प्रणतास्पदाम्। ॐ ऐं ह्रीं क्लीं चामुण्डाय च ॐ ग्लौं ॐ क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय च ज्वल हं सं लं शं फट् स्वाहा। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगदोखिलस्य प्रसीद विश्वेश्वरी पाहि विष्णु तमीश्वरी देवी चराचरस्य। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्युर्मुक्षीमामृता। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं छं फट् स्वाहा। रोगान् शेषान् अपहंसि दुष्टा दुष्टा दुकामान् सकनान् विश्वान् त्वामाश्रितानां नैर्बन्नराणां त्वामाश्रिताय शरदां प्रयान्ति। ह्रीं भुवनेश्वर्यै नमो नमः। बलिभागं निवेदयामि। हस्तोपक्षाल्यः शं शक्राय नमः। विप्राणां पूजनम्। ॐ नमो सुरन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमः कमलनाभाय नमस्ते जलशाहिने नमस्ते केशवानन्द वासुदेवा नमोऽस्तुते। वासनान्द वासुदेवस्य वासितं भुवनत्रयं सर्वभूतानि वासोऽस्मि वासुदेव नमोऽस्तुते। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभाविनि व्योमलव्याप्तदेहाय दक्षिणामूर्तये नमः। हरिः ॐ मायिकेत्वोर्जेत्वा वायवस्तादेवो वा सविता प्रार्भयतु श्रेष्ठतमाय कर्मण आप्य यद्वपत्न्या इन्द्राय भाग प्रजावती रणमीवा लक्ष्मा महावस्तेन ईशतमा घषद्गुंसो ध्रुवा अस्मिन् गोपतौ स्याद्भवे जज्जमानस्या पशु पाहि वसोः पवित्रमसि यो नसि पृथिव्यसीमा तर्षवर्णो गल्मो सि पशवाधा असि परमेण धामना गुण भामना दृगो हसुवमा हव्वा माति तुजन्यापतिर् बाहरी गीता बसोः पवित्रमसि बसोः पवित्रे न शतधारेण सुभवा कामदुक्षाः सा पिशवायुः सा पिशवकर्मणा सा पिशवाधायाः इन्द्रस्य भागगो सोमेन ततितचमी विष्णोर्हव्यगो रक्षा अग्ने व्रतपदे व्रत चारियामि ताक्षिक यन्तन्मे राध्वताम् इदमहमनृतात् सद्यमुपैमेपि कस्तवाजो नकति सतवाजो नकति कस्तमै तवाजो नकति तस्मै तवाजो नकति कर्मणे वाङ्मे खावयाम प्रत्युष्टगो लक्षः प्रतिष्ठा आरातयो निष्ठप्रतग् लक्षो निष्ठपदा आरातया ऊर्वन्तरिक्षमन्वेमि दोरसि दूर्वदूर्वन्तं दूर्वतं जोस्मा दूर्वतितं दूर्वजं वयं दूर्वामः देवानामसि वन्नितमग् सस्नितमं बप्लितमं दुष्टतमं देवहूतमं हरिहुतमसि हविर्वृत्न्यानन्द्रिको हस्वमाहवारमाते दशन्यापतिर्हरि रेखिता विष्णुस्त्वा क्रमता मुरुवा ताजाया पहतग् लक्षो जच्छन्तां पञ्च देवस्त्वा सवितुः प्रसवेश्विनो बाहुभ्यां भूषणो हस्ताभ्याम् अग्नये जुष्टं गृह्णाम्यग्नेगो माभ्यां जुष्टं गृह्णामि भूतायतवानाला यते येश्वरविरुह्य तं खन्द्रिगो हन्ता दुर्जाः पृथिव्या मोर्वन्तादिक्षमन्वेमि पृथिव्यास्त्वा न भोसादियम्यादित्या उपस्थिग्नि हव्यगो लक्ष पवित्रे स्तो वैष्णव्यो सावितुर्भः प्रसव उत्पुनाम्य चिदरेण पवित्रेण सूर्यस्य रश्मिभिः देवीः रापो अग्ने गोवो अग्रे पुवोग्र इम मदिया जज्ञन्नयता ग्रे जज्ञापातिगो सोधातं जज्ञापाति देवजुवं हरिः ॐ। मन।